Please do subscribe to Prajabheri News Channel. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्मभूर्वभुवश्वरो गणादीं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेरदुल्सितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारासन्धिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदं चोर्दं हस्ते बिभ्राणामूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च शिष्टादो वृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुधाय श्रीवर्धमूर्तये नमः। बोलो गजानंद भगवान की जय।